नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा गोविन्दातश्रीमन्नारायणीये चतुर्नवतितमदशकः तत्त्वज्ञानोत्पत्तिप्रकारवर्णनं बन्धमोक्षस्वरूपवर्णनं भक्तिप्रार्थनावर्णनं च शुद्धानिष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादि व्यपगतमखिल व्याप्तमावेदयन्ते नानात्वस्थौल्यकार्श्या दितुघुणजवपुस्सङ्गतोऽध्यासितं ते ब्रह्मे दारुप्रभेदेषु इव महदनुता दीप्तता शान्ततादि दी। शुद्धा निष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादि व्यपगतमखिलव्याप्तमावेदयन्ते नानात्वस्तौल्यकार्श्यादितुगुणजवपुस्सङ्गतोऽध्यासितं ते ब्रह्मेर्दारुप्रभेदेषु इव महदनुता दीप्तता शान्ततादी आचार्याख्याधरस्तारणिसमनुमिलच् शिष्यरूपोत्तरन् या वेदोद्भासितेन स्फुटतरपरिभोधाग्निनादय्यमाने कर्मालीवासनातत्कृतनुभुवन भ्रान्तिकान्तारपूरे दाज्ञाभावेन विद्या शिकिनि च विरते त्वन्मही कल्ववस्था एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायः नैकान्तात्यन्तिकास्ते कृषिवदगदशां गुण्य गुण्यशङ्कर्मयोगुण्यषट्कर्मयोगाः दुर्वैर् कल्यैरकल्या अपि निगमपतास्तत्पलान् यप्यवाप्ता मत्तास्त्वां विस्मरन्तः प्रसजति पदने यां यांत्यनन्तां विषादान द््वलोका धन्य लोकः कनु क्वनु भयरि रहितो यत् परार्दद्वयान्ते त्वद्भीत सत्यलोके पिन सुख वसति एवं भावे तो धर्मार्जित बहुतमसा काकता नारकाण तन्मे चिंदीबंधम भरद कृपण बंधो कृपापूर सिंधु याथार्थ्यामयस्ई बहिम विभो वस्तु तो बंधमोक्ष मया स्वप्नाभोधो पमोतों बद्दे जीवद्दी मुक्तिम् गातावदी च तावती तावदेको बुंगते देहगद्रुमस्तो विषय पालरसाना परो निर्ब्यता आत्मा जीवन मुक्तत्वमेवम् विदामिति वजसा किं पालम धूरा धूरे तन्नामा शुद्ध बुद्धे नच लघु मनस शोधनम भक्ति तोनयत तन्मे विष्णु कृशीष्टा स्वय कृत सकल प्रारपण भक्ति भारम एनस्याम मंशुकिंचे गुरु वचन मिले त्वत्प्रभोदस्त्वधात्मा शब्द ब्रह्मण्यपिह प्रयतित मनस न जानन्ति केचित् कष्टं वन्द्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामास्सकलमलहरा दिव्यलीलावताराः सच्चित् सान्द्रं च रूपं तव न निगदितं तां न वाचं ब्रियासं यो यावान् यादृशो वा त्वमिदकिमपि नय भाव गच्छामि भूमन एवत एवंचानन्य भाव त्वदनु भजनमे वाद्रिये चैद्य वैरिन् त्वल्लिंगानां त्वदंग्री प्रियजन सदसाम् दर्शन स्पर्शनादि पूयान्मे त्वत्प्रपूजा नतिनुति गुणक गुनकर मानुकी त्याधरोपी यद्यलब्येत तत्त्यत तव समुपहरतम देवदासो समिते हम तव भवतु मार्जनाद्यम बावतो मामोहुँ कर्मनिर्मायमेव सूर्याग्निब्राह्मणात्मा दिशु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभीष् यन्दतां भक्तियोगः ऐक्यं ते दानहोम व्रतनियमतपसाङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रं भक्तेष्वन्येषु भूय स्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव द्रडय हरगधान् कृष्णवातालयेश ऐक्यं ते दानहोम व्रतनियमतपस्साङ्ख्ययोघैर्दुरापम्

நாராயணா கிலகுரோ பகவன் நமஸ்தே சர்வத்ரு கோவிந்த நாம் சங்கீதனம் கோவிந்தா கோவிந்தா